अमेरिकादेशे पूर्वं डिस्मेण्टल् हिन्दुत्व इति काचित् अन्तर्राष्ट्रीयसङ्गोष्ठी जाता। भारते स्टालिन् पुत्रः तमिळ्नाडुराज्यस्य मुख्यमन्त्री महोदयस्य पुत्रः सनातनं समापनीयम् इति घोषणां कृतवान् अस्ति। तस्य एव अनुवर्तनं खर्गे महोदयस्य पुत्रः अपि कृतवान्। सः कर्णाटकराज्ये मन्त्री अस्ति। पुनः कोलम्बिया विश्वविद्यालयतः भारतं प्रति वोकिज़म् इति कश्चन नूतनः प्रकारः प्राप्तः अस्ति। संक्षेपेण वक्तव्यं चेत् कुलं नास्ति, परिवारः नास्ति, समाजः नास्ति, देशः नास्ति, राष्ट्रं नास्ति। मम ऐडेण्टिटी पृथकेव अस्ति। अहं पृथकेव तस्य निर्माणं करिष्यामि इति धारणा यूनां मनसि आरोपिता भवति। तस्य कारणेन इदानीं तथा चिन्तनं च आरब्धम् अस्ति यूनां मनसि कि वयं पठित्वा आर्थिकदृष्ट्या स्वावलम्बिनः भविष्यामः। पुनः 1 BHK फ्लैट स्वीकृत्य निवासं करिष्यामः। विवाहस्य आवश्यकता नास्ति। पत्युः आजीवनं सेवा किमर्थं करणीयम्। पुनः सन्ततिः भवति चेत् तेषां संगोपनं, तेषां वर्धनं, स्थायित्वम् इत्यादि विषये महत् चिन्ता करणीया भवति। महती चिन्ता। तदपि किमर्थं करणीयम्। अतः आवश्यकतां सत्यां केनापि सह कानिचन दिनानि यापयित्वा आवश्यकतायाः पूर्ततां कुर्मः, विवाहं न कुर्मः इत्यादि लक्षणानि भारते सन्ति, अमेरिकातः एव आगतानि सन्ति। अतः समाजस्य स्थितिः अग्रे का भवेत् इति चिन्ताविषयः अस्ति। स्नेक्स् इन् गैञ्जेस् इति पुस्तकं भवद्भिः पठितं स्यात्। अत्रत्येव लेखकः अस्ति अमेरिकादेशतः राजीव मल्होत्रा। अतः बहुविधविवरणानि उपलब्धानि सन्ति किं किं प्रचलति विश्वे। अतः तस्य प्रभावः समाजस्य उपरि, परिवारस्य उपरि या नूतना श्रेणी इत्युक्ते पीढ़ी हिन्द्यां तेषाम् उपरि तु भवति एव। तस्य निराकरणं किं, कथं कुर्मः इति चिन्ताविषयः अस्ति। तत्र संस्कृतज्ञानां पात्रम् अधिकं महत्त्वपूर्णम् अस्ति। कारणं ये विमर्शाः समाजे स्थापिताः, चर्चिताः, तत्र शास्त्रेषु किं किम् अस्ति इति तेव वक्तुं शक्नुवन्ति ये शास्त्रं जानन्ति। उदाहरणार्थं भारते रामायणस्य विषये मध्ये मध्ये केचन राजनेतारः वक्तव्यानि वदन्ति। तैः संस्कृतं न पठितं, वाल्मीकि रामायणं न जानन्ति, कारणं संस्कृतं न जानन्ति। किन्तु यत्किमपि मनसि आगच्छति तर्कदुष्टं वदन्ति। तेषां विरुद्धम् इति दायित्वमस्ति। इतोपि एकं दायित्वं स्वगृहे अपि तस्य प्रभावः न भवेत्। अतः भारते अस्माभिः एकः नूतनः आयामः आरब्धः अस्ति, गृहशिक्षा इति।
गृहशिक्षा इत्यस्य अर्थः यत्किमपि विद्यालयेषु महाविद्यालयेषु विश्वविद्यालयेषु न पाठ्यते किन्तु पाठनयोग्यम् अस्ति तत्सर्वम् अस्माभिः गृहे एव पाठनीयं। तस्य व्यवस्था गृहे करणीया। बहुभिः कदाचित् मलयाळं भाषायां केरल फाइल्स, हिंदी भाषायां केरल स्टोरी इति चलचित्राणि कदाचित् दृष्टानि स्युः। तेन बोधः स्वीकरणीयः। ये नूतनश्रेण्यां सन्ति तेषां ज्ञानं किमपि नास्ति, अतः अज्ञानिनः भूत्वा ते कुत्रापि प्रवाहिताः भवन्ति। तत्सर्वं मा भवतु इति यदि इच्छा अस्ति तर्हि गृहे पाठनम् अनिवार्यम्। तस्य दायित्वं तु अन्ये स्वीकर्तुं न शक्नुवन्ति, अस्माभिः स्वीकरणीयम्। अतः के अंशाः तादृशाः ये पाठयितुं योग्याः इति परस्परं चर्चां कृत्वा कथं पाठनीयम् एतस्य विषये सर्वैः प्रयत्नः करणीयः। केवलं मम परिवारः इति न, मम परिवारः तु विस्तीर्णः। कारणम् अहं संस्कृतभारत्याः कार्यकर्ता, अतः मम सम्पर्के ये केऽपि सन्ति तेषां परिवाराः अपि मम एव परिवारः इति मत्वा अस्माभिः तत्रापि प्रयत्नः करणीयः। अतः गृहेषु के विषयाः चर्चनीयाः ज्ञात्वा चर्चनीयाः तेषाम् आवलिं कृत्वा तेषां विषये ये प्रश्नाः भविष्यन्ति तेषाम् उत्तराणि कानि इति ज्ञात्वा अस्माभिः सिद्धतां कृत्वा पाठनस्य आरम्भः करणीयः। तस्य आवश्यकता अस्ति, अनिवार्यता अस्ति। इतोपि एका अपेक्षा अस्ति। भारते नूतना शिक्षानीतिः आगता, अस्मिन् शैक्षिकवर्षे तस्य क्रियान्वयनम् अपि आरब्धम्। नीतौ प्रतिपृष्ठं भारतीय ज्ञान परंपरा इति कश्चन वाक्यप्रयोगः अस्ति। आङ्ग्लभाषायाम् इंडियन नॉलेज सिस्टम इति उच्यते। तस्य अर्थः संस्कृत साहित्ये लौकिकानि अलौकिकानि च शास्त्राणि सन्ति। अलौकिकशास्त्राणि कानि इति तु सर्वे जानन्ति, किन्तु लौकिकशास्त्राणां विषये बहु ज्ञानं नास्ति। लौकिकशास्त्राणि एतस्य अर्थः नश्वरजगतः विषये यानि शास्त्राणि वदन्ति तानि। प्रचलितभाषायां वदामः चेत् भौतिकं, रसायनं, वनस्पतिशास्त्रं, जीवशास्त्रम् इत्यादि। तेषु शास्त्रेषु भारतीयं चिन्तनं किम् इति साम्प्रतं तु प्राध्यापकाः अपि न जानन्ति, छात्राः अपि न जानन्ति, किन्तु ते जानीयुः इति सर्वकारस्य इच्छा अस्ति, अस्मत्सदृशाणामपि इच्छा अस्ति। कारणम् अस्माकं पूर्वजैः अस्माकं निमित्तं यत्किमपि संरक्षितं ज्ञानमस्ति तत् ज्ञात्वा तस्य वितरणं सम्पूर्णे विश्वे करणीयम् इति अस्माकं लक्ष्यम्। अतः आदौ अस्माभिः तस्य ज्ञानं करणीयं, तस्य वितरणम् एतस्य अर्थः तस्य पाठनं, तस्य लेखनं च। प्रत्यक्षं पाठयितुम् अवसरः सर्वेषां कदाचित् न स्यात्, किन्तु यदि पुस्तकरूपेण पुस्तिकारूपेण वा किमपि लिखितम् अस्ति तर्हि तस्य प्रसारणम् आविश्वं शक्यते। अत्र अमेरिकादेशे लौकिकशास्त्राणि पठित्वा तत्र
बहूनाम् अग्रेसरत्वम् अपि अस्ति। तेषु ये संस्कृतं जानन्ति तैः एषः उपक्रमः करणीयः। स्वस्वविषयस्य भारतीयं ज्ञानं प्राप्य तस्य निमित्तं लेखनं करणीयम्। यदि लघु लघु पुस्तिकाः भवन्ति तर्हि तासां प्रकाशनं संस्कृतभारती भारतं करिष्यति। अतः क्रमशः शृङ्खला पुस्तिकानां निर्मिता भवेत् इति अपेक्षा अस्ति। तो एतत् कार्यम् अत्र शक्यते। अतः एषा एका अपेक्षा। साम्प्रतं भारते NCERT इति काचित् संस्था केन्द्रीयसर्वकारस्य, तेषां दायित्वं पाठ्यपुस्तकानां निर्माणं। तु प्रति पाठ्यपुस्तकं प्रथमः अध्यायः भारतीयज्ञानपरम्परा विषये इत्युक्ते यस्य विषयस्य पाठ्यपुस्तकं तस्य विषयस्य इतिहासः इति प्रथमः पाठः भवेत् इति निर्धारितम् अस्ति। तस्य विषये लेखनं प्रचलति। अग्रे अपि तस्य अनुवर्तनम् अग्रे सरणम् इति अस्ति। सर्वकारेण आश्वासनं दत्तमस्ति कि विभिन्नानां शास्त्राणां पाठनं केवलम् आङ्ग्लमाध्यमेन न भविष्यति, अपरस्यामपि भाषायां पाठनं भविष्यति। तस्य निमित्तमपि लेखनं, पारिभाषिकशब्दानां निर्माणम् इत्यादि बहुविधकार्याणि तत्र चलन्ति। तत्र अमेरिकादेशे भूत्वा भवन्तः यदि साहाय्यभूताः भविष्यन्ति चेत् उत्तमम्। अतः एषा एका अपेक्षा। अस्माकं समीक्षायोजनागोष्ठ्याः प्रारम्भे एव अध्यक्षमहोदयैः अपेक्षा कृता अस्ति सम्भाषणशिबिराणाम् आधिक्येन चालनं करणीयमिति। भाषा सुष्ठुः भवेत् इति अपि अपेक्षा तेन कृता अस्ति। चर्चा अपि जाता। भारते अपि वयं कष्टम् अनुभवामः महानगरेषु विशेषतः। कारणं प्रतिदिनं होराद्वयं समयं दातुं बहवः अनुत्सुकाः सन्ति। व्यावहारिकम् अपि अस्ति तथा। अतः अस्माभिः तत्र प्रयोगः अपि आरब्धः। प्रतिनित्यम् 1 होरा पाठनं। 20 होरात्मकः पाठ्यक्रमः अस्ति अस्माकं सम्भाषणशिबिरस्य। तु 10 दिनानाम् अपेक्षया 20 दिनानि यावत् पाठयामः। तत्रापि तादृशम् अनुभूतं ये पाठ्यबिन्दवः सन्ति 10 दिनानां ते कदाचिदेव पूर्णाः भवन्ति। कारणम् उपस्थापनं, प्रयोगः, अभ्यासः इति त्रिविधरूपेण वयम् एकां बिन्दुं पाठयामः। तु समयस्य मर्यादा अस्ति इति कारणेन अभ्यासः बहु अल्पः भवति। अग्रे गन्तव्यमस्ति। सर्वे बिन्दवः समापनीयाः इति। तेन वाक्यानां निस्सरणं मुखात् भवेत् इति या अपेक्षा सा पूर्णा न भवेत्। अतः तत्र इतोपि संशोधनं शक्यते। 20 दिनात्मकं शिबिरम् एतस्य अपेक्षा 1 मासं यावत् शिबिरं 30 दिनानि यावत्। तेन सुष्ठुरीत्या सर्वविधबिन्दूनां पाठनम् अभ्यासः शक्यते। अतः परिस्थित्यनुगुणं तत्र परिष्कारः शक्यते। किन्तु बिन्दूनां पाठनं तु करणीयमेव। तत्तु अनिवार्यं। कथं करणीयं, कथं व्यावहारिकं भवेत् इति सर्वे स्वस्वस्थाने चिन्तयितुं शक्नुमः। परिष्कारः भाषायां तु आवश्यकः एव। यथा अत्र मया या भाषा श्रुता तत्र सामान्य एकः दोषः बहूनां जातः। तस्य सूत्रं तु सर्वे न जानन्ति,
तारकप्रकरणे एकं सूत्रमस्ति, अभितः परितः समयानिकषः प्रतियोगेऽपि। सूत्रं दीर्घमस्ति, स्मरणे स्थातव्यमिति नास्ति, अतः लघुरूपं तस्य वदामि। प्रतियोगे द्वितीया इति स्मरणे भवितुमर्हति। यदा यदा वयं प्रति इति शब्दस्य प्रयोगं करिष्यामः तदा द्वितीया विभक्ति योजनीया इति स्मरणे भवेत्। अतः प्रतिकेन्द्रं प्रतिविभागम् इति एव वक्तव्यं। सप्तमीविभक्त्याः प्रयोगः न करणीयः, तद् दोषाय इति एकम् उदाहरणं केवलं मया उक्तम्। अहं तु व्यावहारिकविज्ञानस्य विद्यार्थी, अतः यत्किमपि पठितं तत् व्यवहारे आनेतव्यम् इति स्वभावः। अतः मम इतोपि कश्चन आग्रहः, अस्माभिः संस्कृतपदानि जातानि, तेषां प्रयोगः केवलं संस्कृतभाषायां करणीयः इति नास्ति। तानि पदानि स्वमातृभाषायामपि शक्यन्ते। अतः स्वमातृभाषा कथनसमये संस्कृतप्रचुरा भाषा किमर्थं न? तेन अस्माकम् अभ्यासः अपि वर्धते। तानि पदानि जिह्वायाम् आरोपितानि भवन्ति, कदापि तेषाम् उच्चारणे क्लेशः न भवति, स्मरणं स्वयमेव आगच्छति। अतः यत्किमपि संस्कृते उच्चारितं तत्सर्वं मातृभाषायां शक्यते। अतः मातृभाषा मिश्रिता मा भवतु, संस्कृतभाषा अपि मिश्रिता मा भवतु। आङ्ग्लपदानि स्वाभाविकतया आगच्छन्ति, किन्तु तस्य निवारणं न्यूनीकरणं यावत् शक्यं तावत् संस्कृतपदानाम् उच्चारणं करणीयं। न स्मर्यते चेत् भारतीयभाषासु यानि पदानि तानि उच्चारणीयानि, तथा कुर्वन्ति चेदपि संस्कृतं भवति। स्वमातृभाषायां यानि पदानि तानि तु बहूनि संस्कृतपदानि एव, वयं न जानीमः तानि संस्कृतपदानि। अतः स्वमातृभाषायाः शब्दम् उपयुज्य संस्कृतं वदामः, किन्तु विदेशीभाषायाः इत्युक्ते आङ्ग्लभाषायाः उच्चारणं कृत्वा अथवा उर्दूभाषायाः उच्चारणं कृत्वा न वदामः। इति भवति चेत् मिश्रणं न भविष्यति। अस्माभिः अत्र एकत्रितः भूत्वा आनन्दस्य अनुभवः प्राप्तः। एषः आनन्दः सर्वदा प्राप्येत। अतः अधिकवारं मेलितुं शक्ष्यामः वा, वर्षे एकवारम् इति साम्प्रतम् अस्माकं व्यवहारः अस्ति। इतोपि मेलनानि अधिकानि करणीयानि इति मम मतं, यद्यपि बहवः भारम् अनुभवन्ति, किन्तु तेन आनन्दः इतोपि वर्धते, सङ्घटनम् इतोपि दृढं भवति। कदाचित् स्थानीयस्तरे, कदाचित् राज्यस्तरे, कदाचित् राष्ट्रस्तरे कथं करणीयं, कियत् व्यावहारिकम् इति भवन्तः चिन्तयन्तु, किन्तु अधिकवारं मेलनम् उपयोगी अस्ति। अतः तस्य विषये पुनर्चिन्तनं कृत्वा सर्वे निर्णयं कुर्वन्तु इति निवेद्य विरमामि। धन्यवादः।